ब्रह्मवैवर्तपुराणं प्रकृतिखण्डः 30 सावित्री उपाख्याने यमसावित्री संवादे कर्मविपाके पापे नरकनिरूपणं विश्वप्राशस्त्यं ब्रह्महत्यादि पदार्थपरिभाषानिरूपणम्। यम उवाच हरिसेवारतशुद्धो योगी सिद्धो व्रती सति तपस्वी ब्रह्मचारी च न याति नरकं यतिः। कटुवाचा बान्धवांश्च खेलत्वेन च यो नरः दग्धान् करोति बलवान् वह्निकुण्डं प्रयाति सः। गात्रलोमप्रमाणाब्दं तत्र स्थित्वा हुताशने गात्रलोमप्रमाणाब्दं तत्र स्थित्वा हुताशने पशुयोनिमवाप्नोति रौद्रे दग्धस्त्रिजन्मनि। ब्राह्मणं तृषितं तप्तं क्षुधितं गृहमागतम् न भोजयति यो मूढस्तप्तकुण्डं प्रयाति सः। तत्र लोम प्रमाणाब्दं स्थित्वा तत्र च दुःखितः तप्तस्थले वह्निकुण्डे पक्षी च सप्तजन्मसु। रविवारार्कसंक्रान्त्याम् अमायां श्राद्धवासरे अस्त्राणां क्षारसंयोगं करोति यो हि मानवः स याति क्षारकुण्डं च सूत्रमानाब्धमेव च स व्रजेत् राजको योनिं सप्तजन्मसु भारते। स्वदत्तां परदत्तां वा ब्रह्मवृत्तिं हरेतु यः यो हरेत् भारते वर्षे विट्कुण्डं च प्रयाति सः। षष्टिवर्षसहस्राणि विड्भोजी तत्र तिष्ठति। षष्टिवर्षसहस्राणि विट्कृमिश्च पुनर्भुवि। परकीयतडागे च तडागं यः करोति च उत्सृजेद्धैव दोषेण मूत्रकुण्डं प्रयाति सः। तद्रेणो भाणवर्षं च तद्भोजी तत्र तिष्ठति। भारते गोधिका चैव स भवेत् सप्तजन्मसु। एकाकीमिष्टमश्नाति श्लेष्मकुण्डं प्रयाति सः। पौर्णमाब्धशतं चैव तद्भोजी तत्र तिष्ठति। पौर्णमाब्धशतं चैव सप्रेतो भारते भवेत्। श्लेष्ममूत्रगरं चैव तद्भोजी तत्र तिष्ठति। पितरं मातरं चैव गुरुं भार्यां सुतं सुतां यो न पुष्णात्यनाथं च गरकुण्डं प्रयाति सः। पूर्णमब्धसहस्रं च तद्भोजी तत्र तिष्ठति।
ततो व्रजेद्भूतयोनिं शतवर्षं ततः शुचिः दृष्ट्वातिथिं वक्रचक्षुः करोति यो हि मानवः पितृदेवास्तस्य जलं न गृह्णन्ति च पापिनः यानि कानि च पापानि ब्रह्महत्यादिकानि च इहैव लभते चान्ते दूषिकाकुण्डमाव्रजेत् पूर्णमब्धशतं चैव तद्भोजी तत्र तिष्ठति ततो नरो भवेद् भूमौ दरिद्रसप्तजन्मसु दत्त्वा द्रव्यं च विप्राय चान्यस्मै दीयते यदि सत्तिष्ठते वसा कुण्डे तद्भोजे शतवत्सरम् ततो भवेत् स चण्डालस्त्रिजन्मनि ततः शुचिः कृकलासो भवेत् सोऽपि भारते सप्तजन्मसु ततो भवेन्मानवश्च दरिद्रोऽल्पायुरेव च पुमांसं कामिनी वापि कामिनी वा पुमानथ यः शुक्रं पाययत्येव शुक्रकुण्डं प्रयाति सः पूर्णमब्धशतं चैव तद्भोजे तत्र तिष्ठति योनिक्रमे शताब्दं च भवेद्भुवि ततः शुचिः सन्ताड्य च गुरुं विप्रं रक्तपातं च कारयेत् स च तिष्ठत् सुकृत्कुण्डे स च तिष्ठत्यसृक्कुण्डे तद्भोजे शतवत्सरम् ततो भवेद्व्याधजन्म सप्तजन्मसु भारते ततः शुद्धिमवाप्नोति मानवश्चक्रमेण च अश्रुस्रवन्तं गायन्तं भक्तं दृष्टा च गद्गदं श्रीकृष्णगुणसङ्गीते हसत्येव हि यो नरः सवसेधश्रुकुण्डे च तद्भोजे शतवत्सरम् ततो भवेत् स चण्डालो त्रिजन्मनि ततः शुचिः करोति खलतां शश्वत् अशुद्धहृदयो नरः कुण्डं गात्रमलानां च स च याति दशाब्दकम् ततः स गार्धभीं योनिम् अवाप्नोति त्रिजन्मनि च शार्गालीं ततः शुद्धो भवेद्ध्रुवम् बधिरं यो सहत्येव निन्दत्येव हि मानवः सवसेत्कर्णविट्कुण्डे तद्भोजे शतवत्सरम् ततो भवेत् स भगिरो दरिद्रः सप्तजन्मसु सप्तजन्म स्वङ्गहीनस्ततः शुद्धिं लभेत् ध्रुवम् लोभात् स्वपालनार्थाय जीविनं हन्ति यो नरः मज्जाकुण्डे वसेत् सोऽपि तद्भोजे लक्षवर्षकम्
ततो भवेत् स शशको मीनश्च सप्त जन्मसु येनादयश्च कर्मभ्यस्ततः शुद्धिं लभेत् ध्रुवम् स्वकन्यापालनं कृत्वा विक्रीणाति हि यो नरः अर्थलोभान् महामूढो मांसकुण्डं प्रयाति सः कन्यालोमप्रमाणाब्दं तद्भोजी तत्र तिष्ठति तं च कुण्डे प्रहारं च करोति यमकिङ्करः मांसभारं मूर्ध्नि कृत्वा रक्तधारां लिहिक्षुधा ततो हि भारते पापे कन्यावित्सुकृमिर्भवेत् षष्टिवर्षसहस्राणि व्याधश्च सप्तजन्मसु त्रिजन्मनि वराहश्च कुक्कुरः सप्तजन्मसु सप्तजन्मसु मण्डूको जलौका सप्तजन्मसु सप्तजन्मसु काकश्च ततः शुद्धिं लभेत् ध्रुवम् व्रतानामुपवासानां श्राद्धादीनां च संयमे न करोति क्षौरकर्म सोऽशुचिः सर्वकर्मसु स च तिष्ठति कुण्डेषु नकादीनां च सुन्दरी तदेव दिनमानाब्दं तद्भोजी दण्डताडितः स केशं पार्थिवं लिङ्गं यो वार्चयति भारते स तिष्ठति केशकुण्डे मृद्रेणुमाणवर्षकम् तदन्ते यावनीं योनिं प्रयाति हरकोपतः शताब्दाच्युद्धिमाप्नोति स्वकुलं लभते ध्रुवम् पितॄणां यो विष्णुपदे पिण्डं नैव ददाति च स तिष्ठत्यस्ति कुण्डे च स्वलोमाप्तं महोल्बणे ततः स्वयोनिं सम्प्राप्य कञ्जः सप्तसु जन्मसु भवेन्मादरिद्रश्च ततः शुद्धो हि दण्डतः यस्सेवते महामूढो गुर्विणीं च स्वकामिनीं प्रतप्तताम्रकुण्डे च शतवर्षं स तिष्ठति अवीरान्नं च यो भुञ्जते ऋतुस्नातान्नमेव च लौहकुण्डे शताब्दं च स च तिष्ठति तप्तके सव्रजेत् राजकीं योनिं कर्मकारीं च सप्तसु महाव्रणी दरिद्रश्च ततः शुद्धो भवेन्नरः यो हि घर्माक्तहस्तेन देवद्रव्यमुपस्पृशेत् शतवर्षप्रमाणं च घर्मकुण्डे स तिष्ठति यशूद्रेणाभ्यनुज्ञातो भुङ्क्ते शूद्रान्नमेव च स च तप्तसुराकुण्डे शताब्दं तिष्ठति द्विजः ततो भवेच्छूद्रयाजी ब्राह्मणः सप्तजन्मसु
शूद्रश्राद्धान्न भोजी च ततः शुद्धो भवेत् ध्रुवम् वाग्दुष्टा कटुवाचाया ताडयेत् स्वामिनं सदा तीक्ष्णकण्टककुण्डे सा तद्भोजी तत्र तिष्ठति ताडिता यमदूतेन दण्डेन च चतुर्युगम् तत उच्चैश्रवा सप्त जन्मस्वेव ततः शुचिः विषेण जीविनं हन्ति निर्दयो यो हि पामरः विषकुण्डे च तद्भोजे सहस्राब्दं च तिष्ठति ततो भवेन्मृगाति च व्रणे स्यात् सप्तजन्मसु कुष्ठे च ततः शुद्धो भवेत् ध्रुवम् दण्डेन ताडयेत् यो हि वृषं च वृषवाहकः भृत्यद्वारा स्वतन्त्रो वा पुण्यक्षेत्रे च भारते प्रतप्ततैलकुण्डे च सत्तिष्ठते चतुर्युगम् गवां लोमप्रमाणाब्धं वृषो भवति तत्परम् दन्तेन हन्ति जीवं यो लौहेन बढीषेण वा दन्तकुण्डे वसेत् सोऽपि वर्षाणामयूतं सति ततः स्वयोनिं सम्प्राप्य चोदरव्याधिसंयुतः क्लिष्टेन जन्मनैकेन ततः शुद्धो भवेन्नरः यो भुङ्क्ते च वृतामांसं मत्स्यभोजी च ब्राह्मणः हरेरणैवेद्यभोजे कृमिकुण्डं प्रयाति सः स्वलोममाणवर्षं च तद्भोजे तत्र तिष्ठति ततो भवेन्म्लेच्छ जाते स्त्रीजन्मनि ततः शुचिः ब्राह्मणशूद्रयाजीयः शूद्रश्राद्धान्नभोजकः शूद्राणां शवदाही च पूयकुण्डं व्रजेत् ध्रुवम् यावल्लोमप्रमाणाब्धं यजमानस्य सुव्रते ताडितो यमदूतेन तद्भोजे तत्र तिष्ठति ततो भारतमागत्य स शूद्रः सप्तजन्मसु महाशूलोदरिद्रश्च ततः शुद्धः पुनर्द्विजः लघुं क्रूरं महान्तं वा सर्पं हन्ति च यो नरः स्वात्मलोमप्रमाणाब्धं सर्पकुण्डं प्रयाति सः सर्पेण भक्षितः सोऽपि यमदूतेन ताडिता वसे च सर्पविज्जीवी ततः सर्पो भवेत् ध्रुवम् ततो भवेन्मानवश्चाप्यल्पायुर्दध्रुसंयुतः महाक्लेशेन तन्मृत्युः सर्पेण भक्षणं ध्रुवम् विधिं प्रकल्प्य जीवांश्च क्षुद्रजन्तुंश्च हन्ति यः सद्दंशमशके कुण्डे जन्ममानधीनाप्तकम्
दिवानिशं भक्षितस्तैरनाहारश्च शब्दकृत् बद्धहस्तपदादिश्च यमदूतेन ताडितः ततो भवेत् क्षुद्रजन्तुर्जातिर्वै यावती स्मृता ततो भवेन्मानवश्च सौङ्गहीनस्ततः शुचिः यो मूढो मधु गृह्णाति हत्वा च मधुमक्षिकाः स एव गारले कुण्डे जीवमानधिनाब्दकम् भक्षितो गरलैर्दग्धो यमदूतेन ताडितः ततो हि मक्षिका जातिस्ततः शुद्धो भवेन्नरः दण्डं करोत्यदण्ड्ये च विप्रे दण्डं करोति च सकुण्डं वज्रदंष्ट्राणां कीटानां वै प्रयाति च तल्लोममाणवर्षं च तत्र तिष्ठत्यहर्निशम् शब्दकृद्भक्षितस्तैश्च ततः शुद्धो भवेन्नरः अर्थलोभेन यो भूपः प्रजादण्डं करोति च वृश्चिकानां च कुण्डेषु तल्लोमाब्धं वसेत् ध्रुवम् ततो वृश्चिकजातिश्च सप्तजन्मसु जायते ततो नरश्चाङ्गहीनो व्याधियुक्तो भवेत् ध्रुवम् यः खादते गुरुं स्वं च धूर्तो धूर्ततया कलः स कुण्डे वज्रदंष्ट्राणां वसेन्मन्वन्तरावधि ब्राह्मणशस्त्रधारीयो ह्यन्येषां धावको भवेत् सन्ध्याहीनश्च मूढश्च हरिभक्तिविहीनकः सत्तिष्ठते स्वलोमाब्धं कुण्डादिषु शरादिषु विद्दशराधिभिश्व ततः शुद्धो भवेन्नरः कारागारे सान्धकारे निबध्नाति प्रजाश्च यः प्रमत्तस्वल्पदोषेण गोलकुण्डं प्रयाति सः तत्कुण्डं तप्ततो याक्तं सान्धकारं भयङ्करं तीक्ष्णदंष्ट्रैश्च कीटैश्च संयुक्तं गोलकुण्डकम् कीटैर्विद्धो वसेत् तत्र प्रजालोमाब्धमेव च ततो भवेन्नीचभृत्यस्ततः शुद्धो नरो भुवि सरोवरादुत्थितांश्च नक्रादीन् हन्ति यः सते नक्रकण्टकमानाब्धं नक्रकुण्डं प्रयाति सः ततो नक्रादिजातिश्च भवेन्नद्यादिषु ध्रुवम् ततः सद्यो विशुद्धो हि दण्डेनैव नरः पुनः वक्षश्रोणिस्तनास्यं च यः पश्यति परस्त्रियाः कामेन कामुको यो हि पुण्यक्षेत्रे च भारते स वसेत् काककुण्डे च
काकैश्चक्षुण्णलोचनः ततः स्वलोममानाब्धं ततश्चान्दस्त्रिजन्मनि स्वर्णस्ते ये च यो मूढो भारते सुरविप्रयोः स च सञ्चानकुण्डं च स्वलोमाब्धं वसे ध्रुवम् ताडितो यमदूतेन सञ्चानैक्षुण्णलोचनः ततो भोजी च तत्रैव ततश्चान्दस्त्रिजन्मनि सप्तजन्म दरिद्रश्च महाक्रूरश्च पातके भारते स्वर्णकारश्च स च स्वर्णवणिक्ततः यो भारते ताम्रचौरो लौहचौरश्च सुन्दरी सस्वलोमप्रमाणाब्धं वज्रकुण्डं प्रयाति वै तत्रैव वज्रविड्भोजी वज्रैश्चक्षुण्णलोचनः ताडितो यमदूतेन ततः शुद्धो भवेन्नरः भारते देवचौरश्च देवद्रव्यादिहारकः सुदुष्करं वज्रकुण्डे स्वलोमाब्धं वसे ध्रुवम् देहदग्धो ह्येतद्वज्रैरनाहारश्च शब्दकृत् ताडितो यमदूतेन ततः शुद्धो भवेन्नरः रौप्यगव्यां शुकानां च यश्चौरसुरविप्रयोः तप्तपाषाणकुण्डे च स्वलोमाब्धं वसे ध्रुवम् त्रिजन्मनि बकसोऽपि श्वेतहंस्तत्रिजन्मनि त्रिजन्मनि बकसोऽपि श्वेतहंसस्त्रिजन्मनि जन्मैकशङ्खचिल्लश्च ततोऽन्ये श्वेतपक्षिणः ततो रक्तविकारी च शूले वै मानवो भवेत् सप्तजन्मसु चाल्पायोस्ततः शुद्धो भवेन्नरः रौप्यकांस्यादिपात्रं च योरेहत्सुरविप्रयो तीक्ष्णपाषाणकुण्डे च स्वलोमाब्धं वसे ध्रुवम् स भवेत् अश्वजातेश्च भारते सप्तजन्मसु ततोऽधिकाङ्गयुक्तश्च पादरोगे ततः शुचिः पुश्चल्यन्नं च यो भुङ्क्ते मुंश्चले जीव्य जीवनः स्वलोममानवर्षं च लालाकुण्डे वसे ध्रुवम् ताडितो यमदूतेन तद्भोजी तत्र तिष्ठति ततश्चक्षुशूलरोगे ततः शुद्धक्रमेण सः म्लेच्छसेवे मषिजीवी यो विप्रभारते भुवि स च तप्तमषिकुण्डे स्वलोमाब्धं वसे ध्रुवम् ताडितो यमदूतेन तद्भोजी तत्र तिष्ठति ततस्त्रिजन्मनि भवेत् कृष्णवर्णः पशुः सति
त्रिजन्मने भवेच्चागः कृष्णसर्पस्त्रिजन्मने ततश्च तालवृक्षश्च ततः शुद्धो भवेन्नरः धान्यादिसस्यं ताम्बूलं यो हरेत्सुरविप्रयोः आसनं च तथा तल्पं चूर्णकुण्डं प्रयाति सः शताब्दं तत्र निवसेत् यमदूतेन ताडितः ततो भवेन्मेषजातिः कुक्कुटश्च त्रिजन्मनि ततो भवेन्मानवश्च कासव्याधियुतो भुवि वंशहीनो दरिद्रश्चाप्यल्पायुश्च ततः शुचिः चक्रं करोति विप्राणां हृत्वा द्रव्यं च यो नरः सवसे चक्रकुण्डे च शताब्दं दण्डताडितः ततो भवेन्मानवश्च तैलकारस्त्रिजन्मनि व्याधियुक्तो भवेद्रोगी वंशहीनस्ततः शुचिः बान्धवेषु च विप्रेषु कुरुते वक्रतां नरः प्रयाति वक्रकुण्डं च वसेत्तत्र युगं सति ततो भवेत् स वक्रांगो हीनांगः सप्तजन्मसु दरिद्रो वंशहीनश्च भार्याहीनस्ततः शुचिः शयने कूर्ममांसं च ब्राह्मणो यो हि भक्षति कूर्मकुण्डे वसेत् सोऽपि शताब्दं कूर्म भक्षितः ततो भवेत् कूर्मजन्म त्रिजन्मनि च सूकरः त्रिजन्मनि विडालश्च मयूरश्च त्रिजन्मनि घृततैलादिकं चैव यो हरेत्सुरविप्रयोः ज्वालाकुण्डं स वै याति भस्मकुण्डं च पातकी तत्र स्थित्वा शताब्दं च स भवेत्तैलपायिकः सप्तजन्मसु मत्स्यस्यान् मोषकश्च ततः शुचिः सुगन्धे तैलं धात्रीं च गन्धद्रव्यं तथैव वा भारते पुण्यवर्षे च यो हरेत्सुरविप्रयो वसे दुर्गन्धकुण्डे च दुर्गन्धं च लभेत् सदा स्वलोममानवर्षं च ततो दुर्गन्धिको भवेत् दुर्गन्धिक सप्तजनो मृगनाभिस्त्रिजन्मनि सप्तजन्म सुगन्धिश्च ततो वै मानवो भवेत् बलेनैव कलत्वेन हिंसारूपेण भासते बले च यो हरेद्भूमिं भारते परपैतृकीं सवसेत्तप्तशूले च भवेत्तप्तो दिवानिशं तप्ततैले यथा जीवो दग्धो भ्रमते सन्ततं भस्मसान्न भवत्येव भोगदेहो न नश्यते
सप्तमन्वन्तरं पापे सन्तप्तस्तत्र तिष्ठति शब्दं करोत्यनाहारो यमदूतेन ताडितः षष्टिवर्षसहस्राणि विक्रमेर्भारते ततः ततो भवेद् भूमिहीनो दरिद्रश्च ततः शुचिः ततः स्वयोनिं सम्प्राप्य शुभः कर्मा भवेत् पुनः छिन्नते जीवितः खड्गैर्दयाहीनः सुदारुणः नरघाती हन्ति नरमर्थलोभेन भारते असि पत्रे च सवसेद् यावदिन्द्राश्चतुर्दश तेषु चेद् ब्राह्मणान् हन्ते शतमन्वन्तरं तदा छिन्नाङ्गश्च भवेत् पापे खड्गधारेण सन्ततम् अनाहार शब्दकृच्च यमदूतेन ताडितः चण्डाल शतजन्माणि भारते सुकरो भवेत् कुक्कुर शतजन्माणि शृगाल सप्तजन्मसु व्याघ्रश्च सप्तजन्माणि वृकश्चैव त्रिजन्मनि सप्तजन्मसु गण्डिस्यान् महिषश्च त्रिजन्मनि ग्रामं वा नगरं वापि दाहनं यः करोति च क्षुरधारे वसेत् सोऽपि छिन्नाङ्गस्त्रियुगं सति ततः प्रेतो भवेत् सद्यो वह्निवक्रो भ्रमेन्महीं सप्तजन्मान्येध्य भोजे कद्योतः सप्तजन्मसु ततो भवेन्महाशूले मानवः सप्तजन्मसु सप्तजन्म गलत्कुष्ठे ततः शुद्धो भवेन्नरः परकर्णोपजापेन परनिन्दां करोति यः परदोषे महातोषे देवब्राह्मणनिन्दकः शोचे मुखे स च वसेत् शोचे विद्धो युगत्रयं ततो भवेत् वृश्चिकश्च सर्पः स्यात् सप्तजन्मसु वज्रकीट सरतजनौ भस्मकीटस्ततः परम् ततो भवेन्मानवश्च महाव्याधिस्ततः शुचिः गृहीणां च गृहं भित्त्वा वस्तुस्तेयं करोति यः काश्चागांश्च मेषांश्च याति गोधामुखं च सः ताडितो यमदूतेन वसेत् तत्र युगत्रयं ततो भवेत् सप्तजनो गोजातिर्व्याधिसंयुतः त्रिजन्मनि मेषजातिश्चागजातिस्त्रिजन्मनि ततो भवेन्मानवश्च नित्यरोगे दरिद्रकः भार्याहीनो बन्धुहीनः सन्तापी च ततः शुचिः सामान्यद्रव्यचौरश्च याते नक्रमुखं युगम् ततो भवेन्मानवश्च महारोगी ततः शुचिः
हन्तिगाश्च गजांश्चैव तुरगांश्च नरांस्तथा स याति गजदंशं च महापापे युगत्रयम् ताडितो यमदूतेन गजदन्तेन सन्ततम् स भवेद् गजजातिश्च तुरगश्च त्रिजन्मनि गोजातिर्म्लेच्छ जातिश्च ततः शुद्धो भवेन्नरः जलं पिबन्ति तृषितां गाम्बारयति यो नरः तच्छुश्रूषाविहीनश्च गोमुखं याति मानवः नरकं गोमखाकारं कृमितप्तोदकान्वितम् तत्र तिष्ठति सन्तप्तो यावन्मन्वन्तरावधि ततो नरोऽपि गोहीनो महारोगी दरिद्रकः सप्तजन्मन्यन्त्यजातेस्ततः शुद्धो भवेन्नरः गोहत्यां ब्रह्महत्यां च यः करोत्यति देशिके यो हि गच्छेदगम्यां च सन्ध्याहीनोऽप्यधीक्षितः प्रतिग्राही च तीर्थेषु ग्रामयाजी च देवलः शूद्राणां सोपकारश्च प्रमत्तो वृषलीपतिः गोहत्या ब्रह्महत्यां च स्त्रीहत्यां च करोति यः मित्रहत्यां भ्रूणहत्यामापापे च भारते कुम्भे पाकं स च वसेत् यावदिन्द्राश्चतुर्दश ताडितो यमदूतेन गोर्ण्यमानश्च सन्ततम् क्षणं पतते वह्नौ च क्षणं पतते कण्टके क्षणं च सप्ततैलेषु क्षणं च तप्ततैलेषु तप्ततोयेषु च क्षणं क्षणं च तप्तपाषाणे तप्तलोहे क्षणं ततः गृध्रकोटिसहस्राणि शतजन्मानि सूकरः काकश्च सप्तजन्मानि सर्पस्यात् सप्तजन्मसु षष्टिवर्षसहस्राणि ततो वै विकृमिर्भवेत् ततो भवेत् स वृषलो गलत्कुष्ठे दरिद्रकः यक्ष्मग्रस्तो वंशहीनो भार्याहीनस्ततः शुचिः सावित्री उवाच ब्रह्महत्या च गोहत्या किं विधावाति देशिची का वा नृणामगम्या वा को वा सन्ध्याविहीनकः अधीक्षित पुमान् को वा तीर्थे प्रतिग्रही द्विज को वा ग्रामयाजे को वा विप्रश्च देवलः शूद्राणां सोपकारकः प्रमत्तो वृषलीपतिः एतेषां लक्षणं सर्वं वद वेद वेदाम्बर यम उवाच श्रीकृष्णे च तदर्चायां मृण्मय्यां प्रकृतौ तथा शिवे च शिवलिङ्गं वा सूर्ये सूर्यमणौ तथा
गणेशे वा तदर्चायाम् एवं सर्वत्र सुन्दरे करोति भेदबुद्धिं यो ब्रह्महत्यां लभेत्तु सः स्वगुरौ स्वेष्टदेवे वा जन्मदातरे मातरे करोति भेदबुद्धिं यो ब्रह्महत्यां लभेत्तु सः वैष्णवेष्वन्यभक्तेषु ब्राह्मणेष्वितरेषु च करोति समतां यो ये ब्रह्महत्यां लभेत्तु सः यो मूढो विष्णो नैवेद्ये चान्यनैवेद्यके तथा हरे पादोदकेष्वन्यत् एव पादोदके तथा करोति समतां यो हि ब्रह्महत्यां लभेत्तु सः करोति समतां यो हि ब्रह्महत्यां लभेत्तु सः सर्वेश्वरेश्वरे कृष्णे सर्वकारणकारणे सर्वाद्ये सर्वदेवानां सेव्ये सर्वान्तरात्मने माययानेकरूपे वाप्येक एव हि निर्गुणे करोत्यन्येन समतां ब्रह्महत्यां लभेत्तु सः पितृदेवार्चनां पौर्वापरां वेद विनिर्मितां यः करोति निषेधं च ब्रह्महत्यां लभेत्तु सः ये निन्दन्ते ऋषिकेशं तमन्त्रापासकं तथा पवित्राणां पवित्रं च ब्रह्महत्यां लभन्ति ते शिवं शिवस्वरूपं च कृष्णप्राणाधिकं प्रियम् पवित्राणां पवित्रं च ज्ञानानन्दं सनातनं प्रधानं वैष्णवानां च देवानां सेव्यमीश्वरम् येनार्चयन्ति निन्दन्ते ब्रह्महत्यां लभन्ति ते ये विष्णुमायां निन्दन्ते विष्णुभक्तिप्रदां सतीं सर्वशक्तिस्वरूपां च प्रकृतिः सर्वमातरम् सर्वदेवे स्वरूपां च सर्वाद्या सर्ववन्दितां सर्वकारणरूपां च ब्रह्महत्यां लभन्ति ते कृष्णजन्माष्टमीं रामनवमीं पुण्यधां पराम् शिवरात्रिं तथा चैकादशीं वारं रविस्तथा पञ्चपर्वाणि पुण्यानि येन कुर्वते मानवाः लभन्ते ब्रह्महत्यां ते चाण्डालाधिकपापिनः वीच्याभुखनने जले शौचाधिकं च ये कुर्वन्ति भारते वर्षे ब्रह्महत्यां लभन्ति ते गुरुं च मातरं तातं साध्वीं भार्यां सुतं सुताम् अनाथान्यो न पुष्णाते ब्रह्महत्या लभेत्तु सः विवाहो यस्य न भवेन्न पश्यते सुतं च यः हरिभक्तिविहीनो यो ब्रह्महत्यां लभेत्तु सः हरेरणैवेद्यभोजी नित्यं विष्णुं न पूजयेत्
पुण्यं पार्थिवलिङ्गं वा ब्रह्महत्यां लभेत्तु सः आहारं कुर्वतीं गां च पिबन्तीं यो निवारयेत् याति गोविप्रयोर्मध्ये गोहत्या च लभेत्तु सः दण्डैर्गास्ताडयेन्मूढो यो विप्रो वृषवाहकः दिने दिने गवां हत्यां लभते नात्र संशयः ददाति गोभ्य उच्छिष्टं याजयेत् वृषवाहकम् भोजयेत् वृषवाहनं स गोहत्या लभेद्ध्रुवम् वृषलेपतिं याजयेद्यो भुङ्क्तेन्नं तस्य यो नरः गोहत्या शतकं सोऽपि लभते नात्र संशयः पादं ददाति वह्नौ च गाश्च पादेन ताडयेत् गृहं विषेधधौताङ्घ्रिः स्नात्वा गोवधमाप्नुयात् यो भुङ्क्ते स्निग्धपादेन शेते स्निग्धाङ्घ्रिरेव च सूर्योदये च द्विर्भोज्ये स गोहत्यां लभेद्ध्रुवम् अवरान्नं च यो भुङ्क्ते योनिजीवी च वै द्विजः यस्त्रिसन्ध्याविहीनश्च स गोहत्यां लभेद्ध्रुवम् पितृंश्च पर्वकाले च तिथिकाले च देवतां न सेवते तिथिं यो हि गोहत्या स लभेद्ध्रुवम् स्वभर्तरि च कृष्णे च भेदबुद्धिं करोति या कटोक्त्या ताडयेत् कान्तं सा गोहत्यां लभेद्ध्रुवम् गोमार्गखननं कृत्वा वपते सस्यमेव च तडागे वा तदूर्ध्वं वा स गोहत्या लभेद्ध्रुवम् प्रायश्चित्तं गोवधस्य यः करोति व्यतिक्रमम् अर्थलोभादथा ज्ञानात् स गोहत्या लभेद्ध्रुवम् राजके दैवके यत्नात् गोस्वामी गां न पालयेत् दुःखं ददाति यो मूढो गोहत्यां स लभेद्ध्रुवम् प्राणिनं लङ्घयेद्यो हि देवार्चायां रतं जलं नैवेद्यं पुष्पमन्नं च स गोहत्यां लभेद्ध्रुवम् शश्वन्नास्तीति वादीयो मिथ्यावादे प्रतारकः देवद्वेषो गुरुद्वेषे स गोहत्यां लभेद्ध्रुवम् देवता प्रतिमां दृष्ट्वा गुरुं वा ब्राह्मणं सति सम्भ्रमान्न न मेद्यो ये स गोहत्या लभेद्ध्रुवम् न ददात्याशिषं कोपात् प्रणताय च यो द्विजः विद्यार्थिने च विद्यां वै स गोहत्यां लभेद्ध्रुवम् गोहत्या ब्रह्महत्या च कथिता चाति देशिकी यथा श्रुतं सूर्यवक्
शास्त्रात् किं भूय श्रोतुमिच्छसि। सावित्री उवाच वास्तवच्चातिदेशे च सम्बन्धे पापपुण्ययोः न्यूनाधिके च को भेदस्तन्मां व्याख्यातुमर्हसि। यम उवाच कुत्रापि वास्तवश्रेष्ठो न्यूनोति देशिकः सदा कुत्रातिदेशिकश्रेष्ठो वास्तवोऽन्यून एव च कुत्र वा समता साध्वी तयोर्वेदप्रमाणतः करोति तत्र नास्थां यो गुरुहत्या लभेत्तु सः पुरा परिचिते विप्रे विद्यामन्त्रप्रदातरे गुरौ पितृत्वमारोपात् वस्तुतः श्रेष्ठ उच्यते। पितुः शतगुणा माता मातुः शतगुणस्तथा विद्यामन्त्रप्रदाता च गुरुपूज्य श्रुतेर्मतः गुरुतो गुरुपत्नी च गौरवे च गरीयसी यथेष्टं देवपत्नी च पूज्या चाभीष्टदेवता विप्रशिव समो यश्च विष्णुतुल्यपराक्रमः राजातिदेशिकाच्छ्रेष्ठो वास्तवो गुणलक्षतः सर्वं गङ्गासमं तोयं सर्वे व्यासः समाद्विजा ग्रहणे सूर्यशशिनोश्चात्रैव समतातयोः आतिदेशिकहत्याया वास्तवश्च चतुर्गुणः सम्मत सर्ववेदानाम् इत्याह कमलोद्भवः आतिदेशिकहत्याया भेदश्च कथितः सति या गम्यानृणामेव निबोध कथयामि ते स्वस्त्रे गम्या च सर्वेषाम् इति वेदे निरूपिता अगम्या च तदन्याया चेति वेदविदो विदुः सामान्यं कथितं सर्वं विशेषं शृणु सुन्दरी अज्ञगम्याश्च या वै निबोध कथयामि ते शूद्राणां विप्रपत्नी च विप्राणां शूद्रकामिनी अत्यगम्याति निन्द्या च लोके वेदे पतिव्रते शूद्रश्चेद् ब्राह्मणे गच्छेत् ब्रह्महत्या शतं लभेत् तत्समं ब्राह्मणी चापे कुम्भे पाकं व्रजेत् ध्रुवम् यदि शूद्रां व्रजेद् विप्रो वृषलीपतिरेव सः सभ्रष्टो विप्रजातेश्च चण्डालात्सोऽधमस्मृतः वेष्टासमश्च तत्पिण्डो मूत्रतुल्यं च तर्पणम् तत्पितॄणां सुराणां च पूजने तत्समं सते कोटिजन्मार्जितं पुण्यं सन्ध्यार्चात् तपसार्जितम् द्विजस्य वृषलीभोगान् नश्यत्येव न संशयः ब्राह्मणश्च सुरापीते विड्भोजी वृषलीपतिः
हरिवासर भोजी च कुम्भीपाकं व्रजे ध्रुवम् गुरुपत्नीं राजपत्नीं सपत्नीं मातरं प्रसूं सुतां पुत्रवधूं श्वश्रूं सगर्भां भगिनीं सतीं सोदरभ्रातृजायां च मातुलाणीं पितृप्रसूं मातुप्रसूं तत्त्वसारं गर्भिणीं भ्रातृकन्यकां शिष्या च शिष्यपत्नीं च भगिनेयस्य कामिनीं भ्रातुपुत्रप्रियां चैवाप्यगम्यामाह पद्मजः एतास्वे कामनेकां वा यो व्रजेन्मानवो धमः स्वमातृगामी वेदेशो ब्रह्महत्या शतं लभेत् अकर्मार्होऽपि सोऽस्पृश्यो लोके वेदेति निन्दितः स याति कुम्भीपाकं च महापापी सुदुस्तरम् करोत्यशुद्धां सन्ध्यां च सन्ध्यां वा न करोति यः त्रिसन्ध्यां वर्जयेद्यो वा सन्ध्याहीनश्च सद्विजः वैष्णवं च तथा शैवं शाक्तं सौरं च गाणपम् योऽहङ्कारान्न गृह्णाति मन्त्रं सोदीक्षितस्मृतः प्रवाहमवधिं कृत्वा यावदश्चतुष्टयम् प्रवाहमवधिं कृत्वा यावदस्तचतुष्टयम् तत्र नारायणस्वामी गङ्गागर्भान्तरे वरे तत्र नारायणक्षेत्रे कुरुक्षेत्रे हरेपदे वाराणस्यां बदर्यां च गङ्गासागरसङ्गमे पुष्करे भास्करक्षेत्रे प्रभासे रासमण्डले हरिद्वारे च केदारे सोमे बदरिकाश्रमे सरस्वती नदीतीरे पुण्ये वृन्दावने वने गोदावर्यां च कौशिक्यां त्रिवेण्यां च हिमालये एष्वन्यत्र च यो दानं प्रतिगृह्णाति कामतः स च तीर्थप्रतिग्राह्ये कुम्भीपाकं प्रयाति च शूद्रातिरिक्तयाजीयो ग्रामयाजी च कीर्तितः तथा देवोपजीवीयो देवलपरिकीर्तितः शूद्रपाकोपजीवीयः सोपकार इति स्मृतः सन्ध्यापूजाविहीनश्च प्रमत्तपतितस्मृतः उक्तं पूर्वप्रकरणे लक्षणं वृषलीपतेः एते महापातकिनः कुम्भीपाकं प्रयान्ति ते कुण्डान्यन्यानि ये यान्ति निबोध कथयामि ते। इति श्री ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे नारद नारायण संवादे सावित्री उपाख्याने यम सावित्री संवादे कर्म विपाके पापी नरक निरूपणं शिव प्राशस्त्यं ब्रह्महत्यादि पदार्थ परिभाषा निरूपणं नाम
त्रिंशोऽध्यायः।